आहारस्त्वपि सर्वस्य, आहारस्त्वपि सर्वस्य त्रिविधो भवति प्रियः, त्रिविधो भवति प्रियः। आहारस्त्वपि सर्वस्य त्रिविधो भवति प्रियः। यज्ञस्तपस्तथा दानं, यज्ञस्तपस्तथा दानं, तेषां भेदमिमं शृणु, तेषां भेदमिमं शृणु। यज्ञस्तपस्तथा दानं, तेषां भेदमिमं शृणु। आहारस्त्वपि सर्वस्य त्रिविधो भवति प्रियः। यज्ञस्तपस्तथा दानं, तेषां भेदमिमं शृणु। आहारस्त्वपि सर्वस्य त्रिविधो भवति प्रियः। यज्ञस्तपस्तथा दानं, तेषां भेदमिमं शृणु।